अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुचरण कमलेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। श्री राम जय राम जय जय राम। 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 सर्वेभ्यो नमो नमः। ऐभमित्तानि अस्माकं चर्चा यत्र प्रचलति तत्र सूर्यसिद्धान्तस्य स्पष्टाधिकारे स्पष्टाधिकारे अस्माभिः केचन विषयाः अधीताः। अत्र स्पष्टपरिधिः साधनं कथं भवेत् इत्यस्मिन् विषये पुनः एकवारं किञ्चित् ब्रवीमि। यतोहि इतः आरभ्य गणनायाः क्रमः प्रारभ्यते। एतावत्पर्यन्तम् अस्माभिः भुजज्यायाः कोटिज्यायाः साधनम् अस्माभिः विहितं। कथं प्रथमे द्वितीये तृतीये चतुर्थे च पादे कथं गतांशज्यायाः गम्यांशज्यायाः आधारेण भुजांशानां गम्यांशानाम् आधारेण कथं भुजज्यायाः कोटिज्यायाः ज्ञातम् अस्माभिः क्रियते। यतोहि तत्र प्रथम तृतीये पादे च समानौ भवतः एवमेव द्वितीये चतुर्थे च पादे समानौ भवतः। अत्र अधुना भूपरिधेः मानम् अत्र उच्यते। तर्हि भूपरिधेः मानं क्षमामि अत्र मन्दपरिधेः शीघ्रपरिधेः मानम् अत्र उच्यन्ते। मन्दपरिधिः किं भवति शीघ्रपरिधिः किं भवति अत्र ध्यानेन शृण्वन्तु। मन्दपरिधिः नाम मन्दपतिवृत्तस्य मध्ये मन्दफलस्य व्यासार्धेन या परिधि भवति अर्थात मन्दान्त्यफलज्यायाः व्यासार्धेन वा मन्दफलस्य व्यासार्धेन क्रियमाणं वृत्तं भवति मन्दनीचोचवृत्तम्। मन्दनीचोचवृत्तं तत् भवति मन्दनीचोचवृत्तम्। मन्दनीचोचवृत्तस्य आधारेणैव स्पष्टग्रहाणां दर्शनं भवितुम् अर्हति। अतः सर्वादौ मन्दपरिधि सामान्यतया मन्दपरिधि मानं किं सामान्यतया शीघ्रपरिधि मानं किं तद्विषये अत्र शास्त्रे यद् लिखितं सर्वादौ मन्दपरिधि मानानि अत्र श्लोक संख्या 34 संख्यायां 35 संख्यायां श्लोक संख्यायाम् अत्र मन्दपरिध्यंशाः अत्र उच्यन्ते। अत्र पश्यन्तु एकवारं। रवेः मन्दपरिध्यंशाः मनवः शीतगोरदाः युग्मान्ते विषमान्ते च नखलिप्तो नितास्तयोः। अत्र किमुच्यते रवेः मन्दपरिध्यंशाः। रवेः नाम सूर्यस्य मन्दपरिध्यंशाः मन्दपरिधेः अंशाः भवन्ति। मनवः
मनवः नाम चतुर्दश मनवः गेया। मनवः चतुर्दश भवन्ति, अतः चतुर्दश अंशाः भवन्ति। चतुर्दश अंशाः भवन्ति मन्दपरिध्यंशाः सूर्यस्य। एवमेव शीतगोः रदाः मन्दपरिध्यंशाः। शीतगोः, शीतः, शीतः रश्मि यशसः। गः नाम रश्मि, गः नाम मयूखः, गा नाम किरणः, गा नाम गतिसूचक शब्दः। अत्र गा शब्दः अत्र मयूख शब्देन अस्य अर्थः क्रियते। शीतगः नाम शीतः रश्मि यस्य सः, सः शीतगः इत्युक्ते चन्द्रः। चन्द्रस्य रदाः, रदाः नाम 32 दन्ताः। वस्तुतः 7 जनेषु केवल 10 जनानामेव 22 दन्ताः भवन्ति। प्रायः सर्वेषां 30 वा 29 वा 28 दन्ताः प्रायः भवन्ति। तत्र परन्तु येषां मुखे 32 दन्ताः भवन्ति तेषां वाणी प्रायः सत्यतामेव निर्वहति, असत्यतां न गच्छति इति व्यवहारिकदृष्ट्या पश्यामः। तत्र तर्कमपि उपस्थापयामि। उच्चारणं कथं भवति? मुखस्य आकृति द्वारा मुख आभ्यन्तरे ये अवयवाः सन्ति, जिह्वा, दन्त, मूर्धा, श्रिक्णी इत्यादयः ये अवयवाः मुखस्य अभ्यन्तरे वर्तन्ते। बहिः बहिः अपि ओष्ठ, बाह्याभ्यन्तरेण अवयवेन ध्वनि अस्माभिः श्रूयते। बाह्याभ्यन्तर अवयवेन अस्माभिः ध्वनि श्रूयते। तत्र ये, परन्तु तत्र मुख्यतया दन्तानां जिह्वायाः महती भूमिका वर्तते। अतः यदि मुखे 32 दन्ताः भवन्ति तदा यावत् प्रवाहः मुखात् बहिः गच्छेत्, गमनीयम्, तावदेव बहिः गच्छति, यावत् स्वीकरणीयं तावदेव स्वीक्रियते। अतः मुखस्य संपूर्ण भागे समीचीना स्थितिः। अतः तत्र तेन तेन मन्त्रेण अपि सिद्धिः शीघ्रतया भवति। मम मम मित्रवत्, मम गुरुवत् मित्रं वर्तते, सोहनलाल जी, हिमाचल प्रदेशीय सः। तर्हि तेषां मुखे 32 दन्ताः। तर्हि यदा यः किमपि वदति स्म तर्हि सत्यतामेव निर्वहति, परन्तु सः क्रुद्धं भूत्वा किमपि अन्यथा वदति स्म तदा अन्येषां तद्वत् एव भवति। अतः सः एकदन्तस्य त्रोटनं कारितं वा। ते यतोहि यदि अस्माकं वाणी यदि अन्येषां कृते दुर्भाग्यशालिनी तदा तस्य औचित्यमेव नास्ति। यतोहि अस्माकं शरीरं तु मानवकल्याणाय एव भवति। यदि एतस्य शरीरस्य यदि मानवकल्याणं न भवति, अकल्याणकारी यदि अस्माकं शरीरं, तद् मृत् शरीरवत् एव। यतोहि न यत्र देशोऽधिति कामनास्ते, न मातृभूमेः चिन्तनं च, न राष्ट्ररक्षा बलिदान भावः, श्मशानतुल्यं नरजीवनं तत्। एताः गुणाः मानव शरीरे भवन्ति एव। यदि न भवन्ति तदा एक गुणम् अपि अस्ति चेत् तदा समाजस्य कल्याणं भवति। अतः अस्माकं दायित्वं वर्तते मानव कल्याणाय। अत्र 32 दन्ताः, रदाः शब्देन 32 संख्यायाः ग्रहणम्। अर्थात् सूर्यस्य मन्दपरिध्यंशाः 14 अंशाः,
चन्द्रस्य मन्दपरिध्यंशाः 32 अंशाः भवन्ति युग्मान्ते। अत्र अपि युग्मान्त विष्मान्त भवति। वृत्तस्य 4 पादाः। प्रथमे तृतीये पादस्य संज्ञा भवति ओज विषम वा। द्वितीय चतुर्थ पादयोः संज्ञा भवति युग्म। अत्र द्वितीये चतुर्थे वा युग्मान्ते पादे सूर्यस्य मन्दपरिध्यंशा भवन्ति 14, चन्द्रस्य मन्दपरिध्यंशा भवन्ति 32। विष्मान्ते च नखलिप्तो नितातयोः तयोः ऊनिताः नखलिप्ता। नख नाम 22 नखाः, हस्तयोः 10 नखाः, पादयोः 10 नखाः, आहत्य 20 नखाः नखाः भवन्ति। नेल्स् इन आङ्ग्लभाषायाम् उच्यते नेल्स्, 20 नेल्स् भवन्ति। अत्र मया सह एकं मित्रं वर्तते रोहितः। रोहितस्य हस्तयोः षड् अङ्गुल्याः, पादे अपि षड् अङ्गुल्याः। यदि आश्चर्येण मया दृष्टं रोहितः वर्तते, दक्षिणहस्ते अपि 6 अङ्गुल्याः, वामहस्ते अपि 6 अङ्गुल्याः, पादे अपि तद्वत्। तर्हि चतुर्विंशतिः नखाः तेषां हस्ते, अङ्गुल्यः अपि तेषां हस्ते वर्तन्ते। अतः तेषां कृते मया उच्यते जिनांशः। यतोहि जैनानां तीर्थङ्करः 24 भवन्ति। अतः यदा कदम्बवृत्तस्य आधारेण क्रान्तिवृत्तस्य निर्माणमपि अस्माभिः क्रियते, तदा ध्रुवात् जिनांशान्तरैः कदम्बवृत्तम्, जिनांश नाम 24 अंशान्तरे। अतः अत्र नक्षशब्देन 20 संख्यायाः ग्रहणमेव क्रियते। अतः लिप्त नाम कला, 20 कला ऊनिताः क्रियन्ते तयोः मानयोः। युग्मान्ते सूर्यस्य मन्दपरिध्यंशाः 14 अंशाः, 14 अंशेषु 20 कला विशोधनेन 13 अंशाः, 40 कलाः मानं भवति मन्दपरिध्यंशानां विषम पदान्ते ओजान्ते वा। एवमेव चन्द्रस्य समपदान्ते 32 अंशाः, विषम पदान्ते 20 कला विशोधनेन भवति 31 अंशाः, 40 कलामिता भवन्ति मन्दपरिध्यंशानां मानं चन्द्रस्य विषम पदान्ते। एवमेव अग्रे अन्येषां ग्रहाणामपि विषम पदान्ते समपदान्ते च मानम् अग्रे उच्यन्ते। युग्मान्ते अर्थाद्रयः। युग्मान्ते अधुना भौमादि पंचताराग्रहाणां मन्दपरिध्यंशाः उच्यन्ते। युग्मान्ते नाम समपदान्ते अर्थाद्रयः। अर्थ नाम 5, अर्थ शब्दस्य अर्थ विषयः, अर्थः विषयः, इंद्रिय, ज्ञानेन्द्रिय, कर्मेन्द्रिय, एतेन शब्देन 5 संख्यायाः ग्रहणं क्रियते। अर्थः कस्यापि अर्थस्य ज्ञानं 5 ज्ञानेन्द्रिय द्वारा, 5 कर्मेन्द्रिय द्वारा एव भवति, न त्वन्यथा। अतः अर्थशब्देन 5 संख्यायाः ग्रहणं। तदा किमुच्यते? अर्थ नाम 5, अद्दि नाम पर्वताः, 7 पर्वताः भवन्ति। तदा आहत्य संख्या भवति 5सप्ततिः। 5सप्ततिः अंशाः मन्दपरिध्यंशाः भवन्ति युग्मान्ते भौमस्य। एवमेव खाग्नि, खा नाम 0, अग्नि नाम 3, तिस्राग्न्यः,
अत्र त्रिंशत् संख्यकाः बुधस्य मन्दपरिध्यंशाः भवन्ति समपदान्ते। एवमेव सुराः सुराः भवन्ति, 33 देवाः भवन्ति, 33 कैटेगरी। प्रायः केचन वदन्ति 33 करोड़, करोड़ नास्ति, कैटेगरी वर्तते। कोटिशब्दः अत्र कैटेगरी कृते प्रयुक्तः। 33 देवाः भवन्ति। अत्र सुराः नाम 33 अंशाः मन्दपरिध्यंशाः भवन्ति बृहस्पतेः गुरोः वा। अत्र सूर्याः नाम सूर्ये 12 आदित्याः भवन्ति। तेषां चित्रं प्रेषयामि। रिपुदमनजी, भवता दायित्वं वर्तते कक्षायाः पश्चात् साक्षात् एव तेषां 12 मासानां स्वरूपं कीदृशं भवति तस्य चित्रं जम्मू जम्मू मध्ये तत्र रघुनाथ मन्दिरे 12 मासानां पृथक् पृथक् चित्राणि तत्र मया प्राप्तानि। तानि सर्वाणि एव प्रेषयिष्यामि वा समूहे। अतः भवता दायित्वं वर्तते। तर्हि मम मम कृते सूचना दातव्या कक्षायाः पश्चात्। 12 आदित्याः भवन्ति सूर्याः। सूर्याः नाम 12। अत्र 12 अंशाः मन्दपरिध्यंशाः भवन्ति शुक्रस्य। नवार्णवः, नव नाम नव, अर्णव नाम महासागरः, अरब हिंद प्रशांत अल्टार्टिक, एते 4 महासागराः। अतः अत्र 49 शनि ग्रहस्य मन्दपरिध्यंशाः भवन्ति समपदान्ते। ओजे विषमपदान्ते भौमादि पंचताराग्रहाणाम् अधुना मन्दपरिध्यंशाः उच्यन्ते। द्व्यगाः द्विशब्देन द्विसंख्यायाः, अग शब्देन अग नग पर्यायः। यदि न्यय तत्पुरुष समासः क्रियते तदा अग् शब्दः भवति। यदि न्यय तत्पुरुष समासः न भवति तदा नग शब्दः भवति। न गच्छति इति नगः, न गच्छति इति अगः। अगः नाम पर्वतः, सप्तपर्वताः। अतः द्वि अग नाम 270 संख्या, 270 अंशात्मकं भवति कुजस्य विषम पदान्ते। वसु यमा, वसु अष्टवसवः, यम शब्देन द्विसंख्यायाः ग्रहणं भवति। अर्थात् अष्टाविंशति अंशाः भवन्ति विषम पदान्ते बुधस्य मन्दपरिध्यंशाः। रदाः पुनः आगत। रदाः नाम दन्ताः, 32 दन्ताः भवन्ति। अतः बृहस्पतेः 32 मन्दपरिध्यंशाः भवन्ति। एवमेव रुद्राः 11 रुद्राः भवन्ति। 11 रुद्राः भवन्ति। अत्र 11 अंशाः मन्दपरिध्यंशाः भवन्ति शुक्रस्य। एवमेव गजाब्दयः, गज नाम 8 गजाः भवन्ति। गजाः नाम प्रजाति भवन्ति 8 गजाः। अब्दी नाम महासागराः, 4 महासागराः। अरब हिंद प्रशांत अल्टार्टिक, एते 4 महासागराः भवन्ति। अतः 48 अंशाः भवन्ति मन्दपरिध्यंशाः विषमपदान्ते। आहत्य एतेषां सर्वेषां समेषां ग्रहाणां तुर्यादिग्रहाणां समपदान्ते विषमपदान्ते च मन्दपरिध्यंशाः उक्ता। एवमेव शीघ्रपरिध्यंशाः अपि भवन्ति। एतेषां प्रयोगः कुत्र भवति? एतेषां प्रभावेन एव ग्रहाः मंदतरतां याति। एतेषां प्रभावेन एव ग्रहाः शीघ्रतरा स्थितिं प्राप्नोति। एतेषां प्रभावेन एव ग्रहाः वक्रतामपि याति। अतः
मन्दपरिध्यंशाः समपदान्ते विषमपदान्ते च किं किं स्यात् कस्य कस्य किं किं स्यात् तस्य उपरि ध्यानं देयम्। एतस्य टेबल अपि निर्मितं वर्तते। अत्र क्रमशः एकवारं वदामि। सूर्यस्य चतुर्दश समपदान्ते सूर्यस्य चतुर्दश चन्द्रस्य 32 कुजस्य पञ्चसप्तति बुधस्य 30 बृहस्पते 33 शुक्रस्य 12 शनेः 49 समपदान्ते एतेषां सूर्यादिग्रहाणां मन्दपरिध्यंशाः भवन्ति। सम विषमपदान्ते सूर्यादिग्रहाणां मन्दपरिध्यंशाः भवन्ति। 13 कला सूर्यस्य मन्दपरिध्यंशाः, चन्द्रस्य 31 कला मिता भवति, कुजस्य 2 कलात्मकमानं भवति, बुधस्य 28 भवन्ति। बुधस्य मन्दपरिध्यंशाः विषमपदान्ते। एवमेव 32 बृहस्पते भवति। 11 शुक्रस्य विषमपदान्ते। एवमेव 48 भवन्ति विषमपदान्ते शनिग्रहस्य मन्दपरिध्यंशाः। यथा मन्दपरिध्यंशाः भवन्ति तद्वत् शीघ्रपरिध्यंशाः अपि शास्त्रे पठितं वर्तते। कथं कथं तेषां मानानि कथं ज्ञायन्ते तद्विषये अपि अत्र उपस्थाप्यते। अत्र तेषां मानानि कथं भवन्ति। कुजादीनामतः शग्रा युग्मान्ते अर्थाग्निदर्शकाः। कुजादीनाम् अतः शग्र्या कुजादीनाम् एव किमर्थं यतोहि सूर्यचन्द्रयोः कृते मन्दपरिध्यंशाः एव भवन्ति, शीघ्रपरिध्यंशाः न भवन्ति। तेनैव कारणेन सूर्यचन्द्रयोः कदापि वक्रतां स्थिति न भवति। अरे भाई, सूर्य चंद्रमा कभी वक्री हो ही नहीं सकते, क्योंकि मंद परिध्यंश उनका होता है, केवल शीघ्र परिध्यंश होता ही नहीं है। जिसको जो नहीं होता उसको जबरदस्ती आरोप नहीं कर सकते। तद्वत राहु केतवश्च कृते कदापि मार्गी स्थिति न भवति, सर्वदा वक्रिणौ स्तः। केवल पंचताराग्रहाणां पार्श्वे एव एतादृशं सामर्थ्यं वर्तते यत् ते एव वक्रिणः अपि भवितुमर्हन्ति, मार्गी अपि भवितुमर्हन्ति। ते एव ग्रहा वक्रिणः मार्गी भवितुमर्हन्ति। तेषाम् एव पंचताराग्रहाणां यथा सामर्थ्यम् अन्येषां ग्रहाणां सूर्यचन्द्रयोः केवल मार्गी स्थितिः भवति, वक्री स्थितिः कदापि न भवति। भौमादि पंचताराग्रहाणां वक्री अपि स्थितिः भवति, मार्गी अपि स्थितिः भवति। अतः भौमादि पंचताराग्रहाणां शीघ्रपरिध्यंशाः अपि अत्र शास्त्रे उच्यन्ते। अतः किमस्ति, कुजादीनामतः शग्रा युग्मान्ते अर्थाग्निदर्शकाः। कुजादीनां शीघ्रपरिध्यंशाः युग्मान्ते भवति, अर्थ अग्निदर्शकाः। अर्थ नाम पंच, अग्नि नाम तीसरा अग्नेः, दर्शका नाम अश्विनी कुमार द्वौ स्तः। दर्शक शब्देन अश्विनी कुमारस्य बोधः जायते। अश्विनौ द्वौ स्तः, एकस्य नाम भवति नासत्य, नासत्य लेखनीयम्। अश्विनी कुमारस्य नाम द्वयम्, नासत्य एकः, अपरश्च दशरथः। तर्हि दशरथ शब्देन अश्विनी कुमारस्य बोधः जायते। अश्विनौ द्वौ स्तः, अत्र अंकानां वामतो गति इत्यनेन 35+200 अंशात्मकं भवति शीघ्रपरिध्यंशाः भौमस्य समपदान्ते। एवमेव गुणाग्निचन्द्राः बुधस्य गुणशब्देन त्रयः, अग्निशब्देन तीसरा अग्नेः, चन्द्रशब्देन एकः, 33+100 अंशात्मकं संपदान्ते बुधस्य शीघ्रपरिध्यंशाः भवन्ति। सूर्यस्य क्षमामि भौमस्य शीघ्रपरिध्यंशाः भवन्ति 35+200 अंशात्मकं, बुधस्य भवति
त्रयस्त्रिंशत् अधिक एकशतम् अंशात्मकं भवति शीघ्रपरिध्वंसाः। खा नगाः, खा नाम शून्य, नग नाम सप्त, सप्तति अंशाः भवन्ति समपदान्ते बृहस्पते शीघ्रपरिध्वंसाः। द्विरसाक्षिणी, द्वि नाम द्वि, रस ज्योतिष शास्त्रे साहित्य शास्त्रे अष्टौ रसाः नवदशाः दशदशाः भवितुमर्हन्ति, परन्तु ज्योतिष शास्त्रे केवल षट् एव रसाः गृह्यन्ते। रसनेन्द्रिय ग्राह्या ये ते एव रसाः अत्र स्वीक्रियन्ते। भैया जीव जिसको बता देगी वही रस है, जीव नहीं बताएगी तो फिर वो रस रस नहीं। जीवा द्वारा येषां रसानां ज्ञानं भवति ते तु षडेव। निर्मल बाबा प्रायः वदन्ति स्म, समोसा चटनी सह खादितव्यं खादनीयं, तदा तत् तेषाम् उपरि आरोपः आगच्छति, परन्तु चटनी इत्यस्य अम्लीय स्वाद भवति। अम्लीय ये जनाः खट्टा खट्टा अम्लीय स्वादं न गृह्णन्ति गृह्णोति स्वीकरोति, तेषां तेषां जीवने नीरसता भवति। जीवन का मजा तो खट्टे में है इति चलचित्रे अपि कदाचित् अस्माभिः श्रुतमेव। अत्र रसशब्देन षट् संख्यायाः ग्रहणं भवति। अक्षिणी नाम नेत्रे द्वे स्तः, अतः आहत्य संख्या भवति शुक्रस्य शीघ्रप्रत्यंशः सम्पदान्ते द्विषष्ट्याधिक द्विशतम् अंशात्मकम्। गोग्न्यः शनि ग्रहस्य, गो नाम नव, नंदिनी आदि नवगावाः, नंदिनी आदि नवगावाः भवन्ति, अतः गो शब्देन ग्रह अपि नव। यदि ग्रह ग शब्देन ग्रहस्य बोधः यदि जायते चेत् तदा नवग्रह अत्र ग शब्देन गृह्यते, अन्यथा नंदिनी आदि नवगावाः अत्र अस्माभिः गृह्यते। अग्नि तिस्रा अग्न्यः अर्थात् एकोनचत्वारिंशत् अंशाः शीघ्रपरिध्वंसाः भवन्ति समपदान्ते। एवमेव अन्येषां ग्रहाणामपि, एतेषां पंचताराग्रहाणां विषमपदान्ते अपि शीघ्रपरिध्वंसाः उच्यन्ते। ओजान्ते, ओजान्ते नाम विषमपदान्ते भौमस्य मध्य शीघ्रपरिध्वंसाः भवन्ति। द्वित्रियमला, द्वित्रियमला द्वित्रिंशत्याधिक द्विशतम् अंशात्मकं शीघ्रप्रतिध्वंसाः भवन्ति भौमस्य। द्विविश्वे, द्वि नाम द्वि, विश्व विश्व शब्देन त्रयोदश संख्यायाः ग्रहणम्। टिप्पणी पुस्तिकायां लेखनीयं विश्व शब्देन, यतोहि चतुर्दश लोकाः भवन्ति। एकस्मिन् लोके वयं स्थिताः, अन्यस्मिन् लोके ये सन्ति, ये केऽपि सन्ति, अन्यस्मिन् ये लोकाः भवन्ति। भूमिम् अतिरिच्य ये त्रयोदश लोकाः भवन्ति, तेषां संज्ञा भवति विश्व। अतः त्रयोदश विश्व, विश्व शब्देन त्रयोदश विश्वः। द्विविश्वे नाम द्वात्रिंशत्याधिक एकशतम् अंशात्मकं भवति विषमपदान्ते शीघ्रप्रतिध्वंसाः। यमपर्वताः, यम शब्देन द्विसंख्यायाः पर्वत सप्तपर्वताः भवन्ति, अतः द्विसप्तति अंशाः शीघ्रप्रतिध्वंसाः भवन्ति विषमपदान्ते बृहस्पतेः। खा तु दशराः, खा शून्य, ऋतु षड्, दश द्वि, षष्ट्याधिक द्विशतम् अंशाः शुक्रस्य शीघ्रप्रतिध्वंसाः भवन्ति विषमपदान्ते। वियत वेदाः, वियत शब्देन वियत नाम आकाशः शून्यं, वेदाः चत्वारः, ऋगादयः चत्वारः, वेदाः चत्वारः, चत्वारिंशत् अंशाः भवन्ति विषमपदान्ते शीघ्रप्रतिध्वंसाः शनिग्रहस्य। एवमेव प्रकारेण
अमेषां गणानां शीघ्रकर्मणि कीर्तिताः एते शीघ्रपरिध्यंशाः भवन्ति शीघ्रकर्मणि एते प्रयुक्ताः भवन्ति अतः एतेषां ज्ञानं महत् उपयोगी भवति एतेषाम् उपरि ध्यानं देयम् यदि एतेषां सम्यक् ज्ञानं न भवति तदा स्पष्टा मंदपरिधेः स्पष्टा शीघ्रपरिधेः ज्ञानं न भवति यदि स्पष्टा मंदपरिधेः शीघ्रपरिधेः ज्ञानं न भवति तदा स्पष्ट मंदफलस्य स्पष्ट शीघ्रफलस्य ज्ञानं न भवति यदि स्पष्ट शीघ्रफल मंदफलस्य ज्ञानं न भवति तदा स्पष्ट ग्रहाणां ज्ञानं कदापि न भवितुमर्हन्ति यदि स्पष्ट ग्रहाणां ज्ञानं न भवति तदा स्पष्ट फलादेशस्य ज्ञानं न भवति तदा या पंक्ति भास्कराचार्येण उक्ता यात्ता विवाहोत्सवजातकादौ खेटे स्फुटदेव फलस्फुटत्वं स्यात्रोच्यते तेन नभश्राणां स्फुटक्रियादिगणितज्ञकिद्यां सा पंक्ति निरसतां याति अतः मनपरिध्यंशानां ज्ञानं शीघ्रपरिध्यंशानां ज्ञानम् अवश्यमेव कर्तव्यम् यतो हि एतानि मानानि तु सामान्यतया भवन्ति परन्तु इतोपि अत्र ह्रासः वृद्धिश्च भवति परिस्थितिवशात् अर्थात स्पष्ट मंद परिध्यंशाः स्पष्ट शीघ्र परिध्यंशाः कथं भवन्ति तेषां साधनमपि अत्र उच्यन्ते अयि भौमित्राणि एतेषां मानं कथम् आगतम् इत्यस्मिन् यदि जिज्ञासां कुर्मः तदा तदा किं क्रियते तदा तिज्याया माने अत्र अनुपातः लिखन्तु टिप्पणी पुस्तिकायाम् अनुपातः लिखन्तु त्रिज्याया माने षष्ट्याधिक-300 अंशाः तदा एक एक ज्या माने एक कला ज्या माने षष्ट्याधिक-300 डिवाइडेड बाय त्रिज्या मानम 3438 3438 3438 360 डिवाइडेड बाय 3438 तदा ज्या शीघ्र शीघ्रांत्य फलज्या परम शीघ्रांत्य फलज्या याम किम तदा गुणा क्रियते शीघ्रांत्य फलज्या द्वारा तदा आहत्य सूत्रं किं भवति शीघ्रांत्य फलज्या मल्टीप्लाई 360 डिवाइडेड बाय त्रिज्यामानं 3438 अनेन किं प्राप्यते अनेन शीघ्रपरिधिः प्राप्यते यानि मानानि यत्र लिखितानि तानि अनेन प्रकारेण साधितानि एव एवमेव मन्दपरिध्यंशानां मानमपि अनेनैव प्रकारेण अस्माभिः ज्ञायन्ते यथा यथा मानानि अत्र अस्माभिः समाधितानि तानि सर्वाणि एतस्य सूत्रस्य आधारेण तेषां ज्ञानमपि अवश्यमेव कर्तव्यम् अधुना मन्दपरिध्यंशाः शीघ्रपरिध्यंशाः अस्माभिः यदि ज्ञायन्ते तदा स्पष्टपरिध्यंशाः मन्दपरिध्यंशाः स्पष्ट शीघ्रपरिध्यंशाः कथं भवन्ति तेषां ज्ञानं कर्तव्यम् अधुना स्पष्ट मन्दपरिध्यंशानां स्पष्ट शीघ्रपरिध्यंशानां ज्ञानं कथं क्रियते तद्विषये उपस्थापयामि अत्र सूत्रे लिखितं श्लोक संख्या 38 संख्यायाम् अत्र लिखितम् ओज्युग्मान्तर गुणा भुजज्यातिज्ययोद्धृता युग्मवृत्ते धनन्नं स्यात् दोजादूनेदिके स्फुटम् ओज युग्मांतरम ओज नाम विषम पदांत युग्म नाम समपदांत अनयोः अंतरम अर्थात ओज युग्मांतरम अत्र किं साध्यते स्पष्ट परिधि साधनम अत्र क्रियते स्पष्ट परिधि साधनम इत्युक्ते मंद स्पष्ट परिधि साधनम
मंद स्पष्ट परिधि साधनम, शीघ्र स्पष्ट परिधि साधनम कथम क्रियन्ते? ओज्युग्मांतर गुणा, ओज्युग्मांतरम यद भवति तस्मिन् माने भुजज्या, भुजज्यायाः गुणः क्रियते। भुजज्या कस्य भुजज्या? शीघ्र केन्द्रस्य भुजज्या, मंद केन्द्रस्य भुजज्या। यदि स्पष्टा मंद परिधि साध्यते तदा ओजुगमांतरम मंद परिध्यंशानाम ओजुगमांतरम स्वीकृत्य तस्मिन् माने मंद केन्द्रस्य भुजज्यायाः मानेन गुण्यते। तदा त्रिज्या उद्धृता, त्रिज्या मानेन विभक्ते सति तदा यद् मानं भवति तद् भवति परिधि फलम। लिखतु टिप्पणी पुस्तिकायां परिधि फलम। मया चित्रे अपि प्रेषितं, यदि हयस्सन्दिने मया यद् प्रेषितं यदि टिप्पणी पुस्तिकायां लिखितं स्यात् तदा तत्र लिखितमेव परिधि फलम। परिधि फलस्य योगः वियोगः अग्रे क्रियते। ओजात् अधिकं युग्मवृत्तम्, यदि युग्मवृत्तम् ओजात् अधिकं भवेत् तदा समवृत्ते, समवृत्ते यदमानं भवति तत्र धनम्, अन्यथा ऋणं भवति। समपदान्ते शीघ्रपरिध्यंशाः माइनस परिधि फलम्, तदा स्फुटपरिधि भवति। एवमेव प्रकारेण मंदपरिध्यंशानां ज्ञानमपि अस्माभिः कर्तव्यम्। अनेन एव प्रकारेण शीघ्रपरिध्यंशानां मंदपरिध्यंशानां मानम् अस्माभिः प्राप्तम्। अत्रोपपत्तौ अपि कपिलेश्वर शास्त्रिणा किमपि लिखितं तद् एकवारं पठामि, उपस्थापयामि वा। इह पठिता ये ग्रहाणां परिधयः ते विषम समपदान्ते, ग्रहाणां परिध्यंशा तु समपदान्ते विषम पदान्ते च पृथक् पृथक् उक्ता। अतः ते च पदमध्ये अभीष्टस्थाने कियन्तः स्युः इति ज्ञानार्थम् अयम् आयासः। समपदान्ते विषमपदान्ते च मंदपरिध्यंशा शीघ्रपरिध्यंशा के भवन्ति तद्विषये तो मानं प्रदत्तं, परन्तु यदि तथा न्यूनम् अधिकं वा यदि ग्रह तस्य स्थितिः स्यात् तदा तस्य ज्ञानं कथं भवेत्, तस्य ज्ञानं कथं भवेत्, तस्य साधनम् अत्र उपस्थाप्यते, तस्य कृते अत्र प्रयासः क्रियते। युग्मा युग्म पदान्तीय परिधयोः अन्तरेण अनुपातः। युग्मा युग्म, युग्म माने अयुग्म माने, अयुग्म नाम विषम पदान्ते, समपदान्ते विषम पदान्ते परिधयोः अन्तरम् अत्र स्वीक्रियन्ते। यदि त्रिज्या तुल्य केन्द्र भुजज्या स्यात् तदा युग्मा युग्म पदान्त परिधयोः एतावत् अन्तरं तदा इष्ट केन्द्र भुजज्यायाः किम् इति अनुपातः। तेन किं भवति? युग्मा युग्म परिधि अन्तरं मल्टिप्लाई भुजज्या डिवाइडेड बाय त्रिज्या, तदा लब्धं फलमिदं, लब्धि या आगच्छति ता तद्फलं भवति परिधि फलं, लब्ध फलं भवति। युग्म पदान्त परिधौ विषम पदान्त परिधौ अधिके सति तदा विशोधिते, तदा विशोधनीयम्, एतद् विशोधनीयम्। एतस्य अभिप्रायः किं भवति? यानि मानानि समपदान्तस्य विषम पदान्तस्य भवति, सम मंदपरिध्यंशाः शीघ्रपरिध्यंशा रूपेण, यदि यदि अत्र युग्म पदान्त परिधौ यद् मानं भवति विषम पदान्त परिधेः अधिके सति ततः अधिकं मानं यदि स्यात् तदा विशोधनीयं, तदा अभीष्ट परिधि स्यात्। एवमेव यतः युग्मांतर परिधेः उपचयः, उपचय नाम
वृद्धि वृद्धि भवति। यदा युग्मान्त परिधि विषमान्त परिधेः ऊनः स्यात्, ऊनः नाम न्यूनं स्यात्, तदा लब्धं फलं युग्मान्त परिधेः उपचयत्वात् युक्तं, तदा तत्तद् योजनीयं भवति। तदा अभीष्ट परिधेः स्यात् युक्तम् एवम् उक्तम्। अनेनैव प्रकारेण स्पष्ट मंद परिध्यंशानां शीघ्र परिध्यंशानाम् अस्माभिः ज्ञानं प्राप्तम्। अत्रचित् रिपुदमनजी स्टॉप। एतस्य स्पष्ट परिध्यंशस्य आधारेण किं प्राप्यते? एतस्य प्रयोजनं किम्? यतोहि अत्र स्पष्ट परिध्यंशाः अस्माभिः साधिताः। एतस्य साधनेन किं लभ्यते? तस्य प्रयोगः किम्? एतस्मिन् विषये अग्रे चलामः। अग्रे यद् प्रतिपादितं तद् भवति मंदफल साधन। मंदफल साधनम् अग्रे वक्ष्यति श्लोक संख्या 39 संख्यायाम्। अत्र पश्यन्तु। तद्गुणे नाम अत्र साक्षात् अस्माभिः यद् प्राप्तं, साक्षात् अस्माभिः प्राप्तं किं प्राप्तं? मंदकेन्द्र भुज फलज्या प्राप्तं। क्षमामि, साक्षात् अस्माभिः स्पष्ट मंद परिधि अस्माभिः प्राप्तं। मंद परिध्यंशानाम् आधारेण मंद स्पष्ट परिध्यंशाः, एवमेव शीघ्र परिध्यंशानाम् आधारेण स्पष्ट शीघ्र परिध्यंशाः अस्माभिः प्राप्ताः। अत्र अधुना किं क्रियते? अत्र मंदफलस्य साधनं क्रियते। मंदफलस्य साधनं कथं भवति? एतस्य क्रियते सर्वादौ तद्गुणे नाम यथा परिध्यंशाः अस्माभिः साधिताः, मंद परिध्यंशाः स्पष्ट मंद परिध्यंशाः अस्माभिः साधिताः, तस्मिन् माने भुजज्यायाः, भुज नाम मंद केन्द्रस्य भुजज्या। ध्यानेन शृण्वन्तु। अत्र त्रैराशिक अनुपात द्वयम् अत्र उपस्थापितम्। एक ही सूत्र में दो सूत्र कह दिए हैं। एकस्मिन् एव सूत्रे सूत्रद्वयम् उपस्थापितम्। एकं सूत्रं लिखतु सर्वादौ। लिखतु एकवारम्। स्पष्ट मंद परिध्यंशाः मल्टीप्लाई मंद केन्द्र भुजज्या। स्पष्ट मंद परिध्यंशाः मल्टीप्लाई मंद केन्द्र भुजज्या डिवाइडेड बाय 360, टोटल डिवाइडेड बाय 360। तेन किं प्राप्यते? तेन प्राप्यते मंद केन्द्र भुजज्यायाः फलम्। मंद केन्द्र भुजज्यायाः फलम् अत्र अस्माभिः प्राप्यते। लिखितं वा? पुनः अग्रे द्वितीय सूत्रं वर्तते। अस्मिन्नेव श्लोके द्वितीय सूत्रं वर्तते। मंद स्पष्ट परिध्यंशाः मल्टीप्लाई मंद केन्द्र कोटिज्या। पुनः एक बारम। मंद स्पष्ट परिध्यंशाः मल्टीप्लाई मंद केन्द्रस्य कोटिज्या डिवाइडेड बाय 360। तदा अनेन किं प्राप्यते? अनेन प्राप्यते मंद केन्द्र कोटि फलज्या। मंद केन्द्र कोटि फलज्या प्राप्तम्। अत्र अस्माकं पार्श्वे द्विधा मानं प्राप्तम्। एकं मानं भवति मंद केन्द्र भुज फलज्या, मंद केन्द्र भुज फलज्या। अपरश्च
प्राप्तम् मन्दकेन्द्रकोटिफलज्या। अत्र अनेन अस्माभिः प्राप्तम् एतावत् पर्यन्तम् अत्र लिखितं तद्गुणे भुजकोटिज्ये। तद्गुणे, गुणे नाम द्विवचनम्, अत्र द्विवचनस्य प्रयोगः अत्र भवति। भुजकोटिज्ये एकस्मिन् स्थाने भुजज्यायाः गुणनम्, अपरस्मिन् स्थाने कोटिज्यायाः गुणनम्। अत्र सूत्रद्वयं मया पूर्वमेव उक्तम्, अत्र लिखितमपि तदा भगणांशेन विभाजितः भगणस्य अंशाः भवन्ति षष्ट्याधिक-300 अंशाः। अतः एतेन अंशेन विभक्ते सति तदा किं प्राप्यते? तद्भुजज्या फलम् धनुर्मान्दं लिप्तादिकं फलम्। अत्र किं किं क्रियते? नोट इशू इज हियर, नेट इशू इज कुत्र भवता पार्श्वे वा मम पार्श्वे? मम पार्श्वे अस्ति किञ्चित् क्लेशः। अस्तु, कदाचित् भ्रष्टः भवेत् कदाचित्। तर्हि चिन्ता मास्तु, रिकॉर्डिंग तु सम्यक्तया भवत्येव। कुत्रचित् क्लेशः अनुभूयमानमस्ति चेत् तदा अधुना टेक्नोलॉजी अस्माकं सह एव कार्यं करोति। टेक्नोलॉजी तु ईश्वरवत् अस्माकं सह। यतोहि एकवारं वदनेनैव सर्वदा रक्षितम्, आकाशे रक्षितम्। सत्यं सत्यम्। अत्र किं भवति? तद्भुजज्यायाः फलं धनु, धनु नाम चापः। यतोहि भुजज्याया यद् भवति, अत्र सूत्रेण किं प्राप्तं? यत्र मन्दकेन्द्रभुजज्या भुजफलज्या यत्र प्राप्तं, तत्र भुजज्यायाः फलं तु चापात्मकं नास्ति, दण्डवत्। यतोहि ज्या तु दण्डवत्, चापः वक्राकारः। अत्र किं प्राप्तम्? अत्र अस्माभिः यद् प्राप्तं तत् दण्डवत् प्राप्तं। यतोहि ज्या प्राप्तं। मन्दकेन्द्र भुजफलज्या प्राप्ता। कथं मन्दकेन्द्र भुजफलज्या प्राप्ता? मंद स्पष्ट मंद परिथ्यंशाः मल्टीप्लाई मन्दकेन्द्र भुजज्या डिवाइडेड बाय 360। अनेन अस्माभिः मन्दकेन्द्र भुजफलज्या प्राप्ता। अत्र ज्या तु दण्डवत् एव, लम्बवत् एव भवति। अतः एतस्य चापः अस्माभिः साधनीयम्। चापः कथं? यथा चापस्य आधारेण ज्या साधितं तद्वदेव ज्या आधारेण चापस्य साधनं भवति। अन्योन्य आश्रित संबंधः अत्र भवति। यथा चापानाम् आधारेण ज्या साधनं तु अस्माभिः प्राप्तमेव, तत्रैव एतस्मात् प्राक् यत् हयस्सन्धिने अस्माभिः परहयस्सन्धिने अस्माभिः यत्र भुजज्यायाः कोटिज्या साधनं कृतं, तत्र तु चापः भवति ज्यामानं साधितं, परन्तु अत्र ज्या भवति चापस्य मानं साधनीयम्। एतस्य कृते विपरीत कर्मः अस्माभिः करणीयम्। अत्र किं भवति? धनुमान्दं लिप्तादिकं फलं। धनु नाम चापात्मकं, मान्दं नाम मन्दफलं भवति। लिप्तादिकं कलादि फलं मन्दफलं भवति। कलादि मन्दफलं भवति चापात्मकम्, अर्थात अंशात्मकं चापात्मकं मन्दफलम् अनेन अस्माभिः प्राप्तम्। अस्मिन् 39 श्लोक संख्यायां मन्दफलस्य साधनं विहितम्। यदि मन्दफलस्य साधनं न भवति तदा सूर्यचन्द्रयोः साधनं न भवति। सूर्यचन्द्रयोः साधनाय मन्दफलम् आवश्यकम्। सूर्यस्य मन्दफलमपि चन्द्रस्य मन्दफलमपि। मन्दफलस्य साधनाय कानि साधनानि अपेक्षितानि? तस्य कृते
स्पष्ट मन्दपरिध्यंशाः अपेक्षिताः। स्पष्ट स्पष्ट मन्दपरिध्यंशाः अपेक्षिताः। मंद केंद्र से भुजज्या अपेक्षिता। अनयोः गुणनं कृत्वा षष्ट्याधिकत्रिशतम् इत्यनेन विभक्ते सति तदा भवति मंद केंद्र भुजफलज्या प्राप्ता। एतस्य ज्यायाः चापः किं भवति? चापः यः भवति स एव तदेव मन्दफलम् इति अत्र उद्घोषितम्, अत्र उपस्थापितम्। एतस्य कृते टीकायाम् अतोप उपपत्तौ कपिलेश्वर शास्त्रिणा बहु सम्यक्ता भणितम्। प्रथमं किं नाम मन्दफलम्? ध्यानेन श्रोतव्यम्। यदि कुत्रचित् क्लेशः अनुभूयमानमस्ति चेत् तदा द्वितीयवारं तृतीयवारं वा आवृत्तिं कुर्मः। अत्र शृण्वन्तु। अत्र सर्वादौ प्रथमं किं नाम मन्दफलम्? किं नाम मन्दफलम्? एतस्मिन् जिज्ञासायाम् अत्र उपस्थाप्यते। गणितागतो ग्रहः भवति मध्यमग्रहः। गणितागत ग्रहः भवति मध्यमग्रहः। मंदोच्चेन शीघ्रोच्चेन च अपकृष्टः। मध्यम ग्रह केन अपकृष्टः? मंदोच्चेन शीघ्रोच्चेन। सूर्य चंद्रयोः केवल मंदोच्चेन अपकृष्टः, परंतु भौमादि पंचतारा ग्रह शीघ्रोच्चेन अपकृष्टाः भवन्ति। अतः अत्र अन्योः स्थितिः अत्र उपस्थापिता। गणितागत आगत ग्रह मध्यम ग्रह। मध्यम ग्रह यदा मंदोच्चेन प्रभावितः अपकृष्टः भवति तदा यावत् अपकृष्टः भवति, अर्थात मध्यम ग्रहात् यावत् अंतरितं भवति स्पष्ट ग्रह तावदेव अंतरं भवति फलम्। मंद प्रतिवित्ते मंद फलम्, शीघ्र प्रतिवित्ते सस्य नाम भवति शीघ्र फलम्। फलम् द्विविधम्। फलम् द्विविधम्, मंद फलम् शीघ्र फलम् च। मंद फलम् कदा? यदा मध्यम ग्रह स्पष्ट ग्रहयोः यावद अंतरं भवति मंद प्रतिवित्ते तावदेव भवति मंदफलम्। यदि शीघ्र प्रतिवित्ते मध्यम ग्रह स्पष्ट ग्रहयोः यावद अंतरं भवति तावद भवति शीघ्र फलम् इति संज्ञा। अत्र वस्तुतः फलोत्पत्तौ इदं कारणम्। अत्र कारणं किमस्ति? फल उत्पत्ति तत्र कारणमस्ति। यत् ग्रह भ्रमणवितस्य प्रतिविताख्यस्य केन्द्रम्। अत्र एकवारं मया पूर्वमेव उक्तम् एतस्मात् प्राक्। प्रतिवित्तं नाम ग्रहा यस्मिन् वित्ते भ्रमन्ति तस्यैव नाम भवति प्रतिवित्तं। ग्रहाणां भावमण्डलानि, ग्रहाणां विमण्डलं यद् भवति, चन्द्रविमण्डलं भौमविमण्डल इत्यादि मण्डलानि यथा चन्द्रादिग्रहाणां मया उक्तानि, तानि सर्वाणि एव प्रतिवित्तानि। सूर्यस्य चन्द्रस्य प्रतिवित्तं भवति। चन्द्राद् आरभ्य शनि पर्यन्तं समेषां ग्रहाणां प्रतिवित्तानि भवन्ति, परन्तु चन्द्रस्य शीघ्र प्रतिवित्तं न भवति, प्रतिवित्तं भवत्येव। अत्र तद्वदेव अत्र उच्यते ग्रहभ्रमणवित्तस्य प्रतिविताख्य केन्द्रं यतो भूगर्भात् अन्यत्र, अतः अन्त्ये फलज्या तुल्यांतरे भवति इति। एतस्य अभिप्रायः किं? ध्यानेन शृण्वन्तु। भूकेन्द्रात् ग्रहं पश्यामः, यत्र ग्रहस्य स्थानं भवति, परन्तु प्रतिवित् केन्द्रात् यदि ग्रहस्य स्थानं पश्यामः तद स्थानम् अनयोः भेदः। दो केंद्र हुए भाई, एक भूमि के केंद्र से, एक क्रांतिवृत्त के केंद्र से। भूमि का केंद्र ही क्रांतिवृत्त का केंद्र, परंतु अन्य केंद्रं भवति प्रतिवित्तस्य केंद्रम्। अर्थात कक्षावृत्ति यदस्ति ग्रहस्य, चन्द्रस्य कक्षावृत्तं यद् वर्तते
तस्य केन्द्रं भूमेः केन्द्रम् अन्योः यावदन्तं भवति तावदेव भवति। अन्त्यफलज्या परमान्त्यफलज्या तावदेव अन्तं भवति अन्त्यफलज्या रूपेण। अत्र परम अन्तरं भवति। तेन किं भवति? भूस्थोदिष्टा अदिष्ट उपलब्धं ग्रहं गणितागत तुल्यं न पश्यति। यह भूमौ उपविश्य दष्टा भवति, यह ग्रहं पश्यति, तस्य कृते गणितागत तुल्यं दृष्टि द्वारा उपलब्ध ग्रह न भवति। अर्थात गणित द्वारा यद अस्माभिः प्राप्तं, वेदेन यद प्राप्तम्, अनयोः अन्तरं भवति। दृष्टा द्वारा वेदेन यद प्राप्तं ग्रह, गणित द्वारा यद ग्रह प्राप्तम्, अनयोः अन्तरं भवति। तेन अन्तरेण एव फलस्य निष्पत्तिर्जायते। तस्य निष्पत्तेः निवारणाय एव संस्कारः अस्माभिः क्रियते। यदि मध्यम ग्रह पृष्ठे स्पष्ट ग्रह अग्रे अस्ति, तदा फलं मध्यम ग्रहे योजनीयं, तदा स्पष्ट ग्रह भवति। यदि यदि स्पष्ट ग्रह पृष्ठे मध्यम ग्रह अग्रे अस्ति, यावद अन्तरं भवति अनयोः मध्ये मध्यम स्पष्ट ग्रहयोः, तावदेव अन्तरं मध्यम ग्रहात् विशोधनीयं भवति, तावदेव फलम्। तेन एव स्पष्टा स्थितिः अस्माभिः प्राप्यते। अतः एतस्य प्रयोजनम् एतदेव अस्ति। अत्र भास्कराचार्येण बहु सम्यक्तया लिखितम्। देखिए कितनी बड़ी बुद्धि भास्कराचार्य की थी। आजकल के वैज्ञानिक वैसे ही इतराते हैं कि हमने बहुत कुछ कर दिया। भास्कराचार्य का सामर्थ्य देखिए। भूमे मध्ये खलु भवलस्यापि मध्यम यतः स्यात्, यस्मिन् वृत्ते भ्रमति खच्चरो नास्ति मध्यम कुमध्ये। भूमे मध्ये खलु भवलस्यापि मध्यम यतः स्यात्। भूमेः मध्ये यः अस्ति तदेव राशिचक्रस्य मध्यम। सूर्यवृत्तस्य केन्द्रं भूकेन्द्रमस्ति। अत्र सर्वादौ भूकेन्द्रं यद् वर्तते तत्रैव क्रान्तिवृत्तस्य वा सूर्यकक्षाया वृत्तस्य केन्द्रं भवति इति प्रथम व्यवस्था। भूवृत्तस्य भूमेः केन्द्रं यद् भवति तदेव भवति क्रान्तिवृत्तस्य केन्द्रं, राशिचक्रस्य केन्द्रं, भाव्य नाम राशिचक्रस्य केन्द्रं। यतो हि मया पूर्वमेव उक्तं, राशिचक्रमपि कल्पितं, न तु वास्तविकम्। सूर्य वस्तुतः सूर्य तु स्वकक्षायां भ्रमन्ति, परन्तु तस्य गणना क्रान्तिवृत्ते अस्माभिः क्रियते। क्रान्तिवृत्तं भूसापेक्षं भवति। अतः राशिचक्रस्य केन्द्रं भूकेन्द्रम् अनयोः अभेदः। क्रान्तिवृत्तस्य यद् केन्द्रं भवति तद् केन्द्रमेव भूवृत्तस्य केन्द्रम्। अतः अत्र तथा उच्यते, भूमेः मध्ये खलु निश्चयेन भावलस्य मध्यम यतः स्यात्, तत्र एव राशिचक्रस्य केन्द्रं यत्र भूकेन्द्रम्। परन्तु यस्मिन् वृत्ते भ्रमति खच्चरो नास्ति मध्यम कुमध्ये। यस्मिन् वृत्ते ग्रहाः चलन्ति भ्रमन्ति वा, तस्य केन्द्रं भूमध्ये नास्ति, भूमेः मध्ये नास्ति। अतः तयोः अन्तरमस्ति। तेन अन्तरेण एव तत्र दीर्घवृत्तस्य कल्पना जाता। यतो हि दीर्घवृत्ते नाभिद्वयम् अस्ति, एन एंड डैश, परन्तु वृत्ते केवल केन्द्रमेकमेव। यदि केन्द्रे ग्रहाः भ्रमन्ति तं स्वीकुर्मः, तदा केन्द्रमेकमेव अस्ति, परन्तु ग्रहाः तु केन्द्रे वृत्ते न भ्रमन्ति, ग्रहाः तु दीर्घवृत्ते एव भ्रमन्ति। अतः तेनैव कारणेन अत्र नाभिद्वयम् अस्ति, केन्द्रम् एकं, नाभिद्वयम् अस्ति। दीर्घवृत्तयोः मुख्य अन्तरं भवति वृत्ते व्यासमेकं, दीर्घवृत्ते व्यासद्वयं, लघुव्यासं, बृहद्व्यासं।
अपरश्च इतोपि वृत्ते षष्ट्याधिक-300 दिग्वृत्ते अपि तद्वत् अंशाः भवन्ति। दिग्वृत्ते वृत्ते वृत्ते राशीनां योजनात्मकमानं समानं, परन्तु दिग्वृत्ते राशीनां योजनात्मकमानं समानं नास्ति। वस्तुतः राशीनाम् अंशात्मकमानं तु वृत्ते दिग्वृत्ते अनयोः समानमेव। 30 अंशानाम् एकः राशिः, परन्तु यावत् भागः 30 अंशेषु दिग्वृत्ते स्वीक्रियते ततः अधिकं न्यूनं वा वृत्ते भवति योजनात्मकमानम्। अतः तत् प्रमुखत्वेन अन्तरं भवति। अनेनैव कारणेन दीर्घवृत्त वृत्तयोः मुख्यतया अन्तरं भवति। तथा वस्तुतः यदि वृत्ते चलन्ति तदा संस्कारस्य आवश्यकता एव नास्ति। अरे भाई, जब हमारी सामने ही बिल्कुल पकड़ में ही हमारे सारी चीज हो तो फिर अंतर क्या होगा? झट से पकड़ लेंगे हम। परंतु अस्माकं पकड़ मध्ये नास्ति ग्रह, बहु दूरे ग्रह गगने चरा भवन्ति, स्वस्वकक्षायां भ्रमन्ति। अतः तेषाम् उपरि अत्र बहु ध्यानं, बहु अन्तरं, बहु संस्काराः क्रियमाणाः वर्तन्ते। तेनैव ग्रहाः साधिताः भवन्ति। अतः तेषां संस्काराणां ज्ञानं सम्यक्तया भवेत्। यदि तेषां स्थापनं, तेषां गणना यदि सम्यक्तया न भवति तदा ग्रहाणां स्पष्टीकरण प्रक्रिया सम्यक्तया न अवगम्यते। यदि ग्रहाणां स्पष्टीकरण प्रक्रिया यदि समीचीना न भवति तदा कथं तेषां फलं समीचीनं भवति, कथं तेषां फलं यथा उच्यते तथा लभ्यते। अतः ग्रहाणां स्पष्टीकरण प्रक्रियायां महत्वपूर्णं स्थानं भवति भुजज्यायाः कोटिज्यायाः, महत्वपूर्णं स्थानं भवति ज्या उत्कर्मज्यायाः साधनस्य, महत्वपूर्णं स्थानं भवति मंदपरिध्यंशाः शीघ्रपरिध्यंशानां, महत्वपूर्णं स्थानं भवति स्पष्टपरिध्यंशानां, स्पष्ट मंदपरिध्यंशानां, स्पष्ट शीघ्रपरिध्यंशानां, महत्वपूर्ण स्थानं भवति फलज्यायाः मानस्य, कोटिज्या कोटिफलस्य ज्ञानं वा भुजज्यायाः फलस्य ज्ञानम्। अनेनैव मन्दफलस्य ज्ञानम् अत्र अधुना अद्य अस्माभिः विहितम्। किमर्थं मन्दफलस्य ज्ञानं क्रियते? यतो हि ग्रहाः स्वस्वकक्षायां भ्रमन्ति, सूर्यक्रान्तिवृत्ते भ्रमन्ति। अतः सूर्यवृत्तं यद् अस्माभिः स्वीकृतं तस्य केन्द्रं भूकेन्द्रम् अस्ति इति अनेन ज्ञायते। परन्तु यदि सूर्यस्य केन्द्रं भूकेन्द्रम् अस्ति तदा किमर्थं मन्दफल संस्कारः सूर्यग्रहे क्रियते? अरे भाई, यदि सूर्य का केंद्र भूकेंद्र है, सूर्य वृत्त का केंद्र भूकेंद्र है और राशियों का केंद्र भी भूकेंद्र है, तो फिर सूर्य में ग्रह संस्कार करने की आवश्यकता नहीं थी। सूर्य ग्रहे मंद मंद सूर्य ग्रहे मंद फलस्य संस्कारः किमर्थं क्रियते? यतो हि यस्मिन् वृत्ते भ्रमति सूर्य तस्य केन्द्रं यद् भवति तद् केन्द्रं राशिचक्रस्य केन्द्रात् अतिरिच्य भवति। अतः सूर्यक्रांतिवृत्ते न भ्रमति इति अत्र गुप्तरूपेण अस्माकं कृते उद्बोधितम्। माधवन महोदयः, कुत्रचित् क्लेशः अनुभूयमानमस्ति वा? अन्म्यूट् कृत्वा। नास्ति नास्ति, अस्तु अस्तु। क्लेशः तत्र इण्टर्नेट् मध्ये अस्ति, किन्तु चलति चलति चलति। चल, यदि इंटरनेट समस्या आगच्छति तदा पश्यन्तु, तत्र राहु इत्यस्य सूक्ष्म वा प्राणदशा तु न प्रचलति। यतो हि राहु इत्यस्य सूक्ष्म प्राणदशा यदि प्रचलति चेत् तदेव तस्य प्रभावः दृश्यते एव। दशा उपदशा, यतो हि महादशा, अंतर्दशा, प्रत्यंतर्दशा,
सूक्ष्म दशा प्राण दशा पंचदा दशा विदिशा भवन्ति। अस्तु, अत्रैव विरम्यते। ओ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। सर्वेभ्यो नमो नमः। शुभं मिलामः।